अद्भ्यः संभृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टा विदधद्रूपमेति तन्मृत्यस्य देवत्वमाजानमग्रे वेदाहमेतं गुरुघं महन्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वातिमितुमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्त्रिभुवनानि विश्वा यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्राह्महे रुचं ब्राह्मं जनयन्तु देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्च ते लक्ष्मी च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्याप्तम् ईषण्णिखाणामुम् इखाण सर्वलोकम् इखाण। हरिः ओम्।